गणपति अथर्वशीर्षम् ॐ भद्रं देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गै तुष्ट्वागुंसस्तनूभिः पिशेम देवहितं यदायु स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदा स्वस्ति नस्ताक्षोऽष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्त्वमसि त्वमेव केवलं कर्तासि मेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अव श्रोतारम् अवधातारम् अवा अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्ताद् अवा अवपुरस्ताद् अवोत्तराता अवदक्षिणाताद् अवचोर्दोताद् अवादराताद् सर्वतो मां पाहि पाहि समन्दात् त्वं वाङ्मयस्त्वं जिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो ज्ञानमयोविज्ञानमयोऽसि सर्वं जगदिदं तुत्तो जायते सर्वं जगदिदं तुत्तत्तिष्ठदे सर्वं जगदिदं तुयिलयमेष्यदि सर्वं जगदिदं त्वयि प्रत्येदि त्वं नभः त्वं चत्वारि वाक्पधानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरो गणादीं पूर्वमुच्चार्यवर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् रेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् बिन्दुरुत्तररूपम् नादसन्दानं सगुंहिता सन्धिः सैषा गणेशविद्यागणकऋषिः निजृद्गायत्रिछन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः ॐ एकदन्दाय विद्महे पत्रतुण्डाय धीमहि तन्नो दन्दिः प्रचोदयाद् एकदन्तं चतुर्हस्तं पाशमङ्गुशधारिणं रथं च वरदं हस्तेर्विभ्राणं मूषिकध्वजं रक्तल्लम्बोधरं शूर्पकर्णकं रक्तवाससम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुगम् विनं देवं जगत्कारणमच्युदम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपदये नमस्ते स्थूलम्बोदरायै गदन्दाय विघ्ननाशिने शिवसुदाय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः हरिः ओ